ॐ श्री गणेशाय नमः। दशरथकृत श्री शनिस्तोत्रम्। प्रसन्नो यदि मे सौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरायावद्यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैव तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीतुष्टो वरं वरं सुव्रता। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदृष्टनमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्ष्याय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरुरगाः। त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे शौरे वारदो भव भास्करे। एवं स्तुतस्तदा शौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कश्। प्रसन्नो यदि मे शौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरायावद्यावच्चन्द्रार्कमेदिनी। याचितं तु महासौरे नन्यमिच्छाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैव तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीतुष्टो वरं वरं सुव्रता। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय। दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदृष्टनमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्ष्याय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरुरगाः। त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे शौरे वारदो भव भास्करे। एवं स्तुतस्तदा शौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देयान कश्। प्रसन्नो यदि मे शौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरा यावद्यावच्चन्द्रार्कमेदिनी। याचितं तु महाशौरे नन्यमिच्छाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्येव तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीतुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदर्भयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदृष्टनमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्ष्याय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हर्षितक्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरुरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे शौरे वारदो भव भास्करे। एवं स्तुतस्तदा शौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कश्। प्रसन्नो यदि मे शौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरा यावद्यावच्चन्द्रार्कमेदिनी। याचितं तु महाशौरे नन्यमिच्छाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैव तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीतुष्टो वरं वरं सुव्रता। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च। नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च। नमो विशालनेत्राय शुष्कोदरभयाकृते। नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदृष्टनमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने। नमस्ते सर्वभक्ष्याय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च। अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च। नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे। तुष्टो ददासि वैराज्यं रुष्टो हर्षितक्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरुरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे शौरे वारदो भव भास्करे। एवं स्तुतस्तदा शौरिर्ग्रहराजो महाबलः। प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कश्। प्रसन्नो यदि मे शौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरा यावद्यावच्चन्द्रार्कमेदिनी। याचितं तु महाशौरे नन्यमिच्छाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं। प्राप्यैव तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीतुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदृष्टनमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्ष्याय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरुरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे शौरे वारदो भव भास्करे। एवं स्तुतस्तदा शौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कश् प्रसन्नो यदि मे शौरे एकश्चास्तु वरः परः। रोहिणीं भेदयित्वा तु न गन्तव्यं कदाचन। सरितः सागरायावद्यावच्चन्द्रार्कमेदिनी याचितं तु महाशौरे नन्यमिच्छाम्यहम्। एवमस्तु शनिप्रोक्तं वरलब्ध्वा तु शाश्वतं प्राप्येव तु वरं राजा कृतकृत्यो भवत्तदा। पुनरेवाब्रवीतुष्टो वरं वरं सुव्रत। नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः। नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदर्भयाकृते नमः पुष्कलगात्राय स्थूलरोम्णेऽथ वै नमः। नमो दीर्घाय शुष्काय कालदृष्टनमोऽस्तु ते। नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः। नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्ष्याय बलिमुख नमोऽस्तु ते। सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदाय च अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते। नमो मन्दगते तुभ्यं निस्त्रिंशाय नमोऽस्तु ते। तपसा दग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय अतृप्ताय च वै नमः। ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात्। देवासुरमनुष्याश्च सिद्धविद्याधरुरगाः त्वया विलोकिताः सर्वे नाशं यान्ति समूलतः। प्रसाद कुरु मे शौरे वारदो भव भास्करे। एवं स्तुतस्तदा शौरिर्ग्रहराजो महाबलः प्रसन्नो यदि मे शौरे वरं देहि ममेप्सितम्। अद्य प्रभृति पिङ्गाक्ष पीडा देया न कश्।